Recording in progress. हरे कृष्णा। आज हम जो पिछले बार हमने दोषवेदी अध्याय का पाठ किया था उसमें से कुछ श्लोक रह गए थे, तो आज बचे हुए श्लोकों का पाठ करेंगे। रागादिरोगान् सततानुशक्तान् अशेषकाय प्रसृतान् शेषान् औत्सुक्यमोहारतिदान् जगान यो पूर्ववैद्याय नमोऽस्तु तस्मै। व्याप्नोति सहसा देहमापादतलमस्तकम् निवर्तते तु कुपितो मलोल्पाल्पं जलौघवत् नानारूपैरसङ्ख्यैर्विकारैः कुपितामलाः तापयन्ति तनुं तस्मात् तद्धेत्वाकृतिसाधनं शक्यं नैकैकशो वक्तुं मतः सामान्यमुच्यते। दोषा एव हि सर्वेषां रोगाणामेककारणम् यथा पक्षी परिपतन् सर्वतः सर्वमप्यहः छायामत्येति नात्मीयां यथा वा कृत्स्नमप्यदः विकारजातं विविधं त्रीन् गुणान्नातिवर्तते तथा स्वधातु वैषम्य निमित्तमपि सर्वदा विकारजातं त्रीन् दोषान् तेषां कोपे तु कारणम् अर्थैरसात्म्यैः संयोगः कालः कर्म च दुष्कृतम् हीनातिमिथ्या योगेन भिद्यते तत्पुनस्त्रिधा हीनोऽर्थेनेन्द्रियस्याल्पः संयोगस्येव स्वेन नैव वा अतियोगोऽति संसर्गः सूक्ष्मभासुरभैरवम् अत्यासन्नातिदूरस्थं विप्रियं विकृतादि च यदक्ष्णावीक्ष्यते रूपं मिथ्या योगः स दारुणः एवमत्युच्चपूत्यादीनिन्द्रियार्थान् यथा यथम् विद्यात् कालस्तु शीतोष्णवर्षाभेदात् त्रिधा मतः स हीनो हीनशीतादिरतियोगोऽति लक्षणः मिथ्या योगस्तु निर्दिष्टो विपरीतस्वलक्षणः कायवाक्चित्तभेदेन कर्मापि विभजेत् त्रिधा कायादिकर्मणो हीना पृथक् प्रवृत्तिर्हीनसंज्ञकः अतियोगोऽतिवृत्तिस्तु वेगोदीरणधारणम् विषमाङ्गक्रियारम्भ पतनस्खलनादिकम् भाषणं सामिभुक्तस्य रागद्वेषभयादि च कर्म प्राणातिपातादि दशधा यच्च निन्दितम् मिथ्या योगः समस्तोऽसा विहवा मूत्र वा कृतम् निदानम् एतद्दोषाणां कुपितास्तेन नैकधा कुर्वन्ति विविधान् व्याधीन् शाखा कोष्ठास्ति सन्धिषु शाखा रक्तादयस्त्वक्च बाह्यरोगायनं हि तत् तदाश्रयामशव्यङ्गगण्डालज्जार्बुदादयः बहिर्भागाश्च दुर्नाम गुल्मशोभादय गदाः अन्तः कोष्ठो महास्रोतः आमपक्वाश्रयाश्रयः तत्स्थानश्चर्यति सारकासश्वासोदरज्वराः अन्तर्भागं च शोभार्शो गुल्मविसर्पविधृतिः शिरोहृदयभस्त्यादिमर्माण्यस्नां च सन्धयः तन्निबद्धाशिरस्नायुकण्डराद्याश्च मध्यमः शिरो रोगमार्गस्थितास्तत्र यक्ष्मपक्ष्मवधार्धिताः मूर्धादिरोगाः सन्ध्यस्ति त्रिकशूलग्रहादयः स्रंसव्यासवधस्वाप सादरक्तोदभेदनम् संगाङ्गभङ्गसङ्कोच वर्तहर्षणकर्षणम् कम्पपारुष्य सौशिर्यशोषस्पन्दनवेष्टनम् स्तम्भकषाय रसता वर्णश्यावोरुणोऽपि वा कर्मणि वा यो पित्तस्य दाहरागोष्मपाकिताः स्वेदः क्लेदश्रुतिः कोथः सदनं मूर्छनं मदः कटुकाम्लौ रसौ वर्णः पाण्डुरारुणवर्जितः श्लेष्मणः स्नेहकाठिन्यकण्डुषीतत्वगौरवम् बन्धोपलेपस्तैमित्यशोभा पक्त्यति निद्रताः वर्णस्वेदोरसौ स्वादुलवणौ चिरकारिता इत्यशेषामयव्यापी यदुक्तं दोषलक्षणं दर्शनाद्यैर्बहितस्तं तत्सम्यगुपलक्षयेत् व्याध्यवस्थाविभागज्ञः पश्यन्नार्तान् प्रतिक्षणं
अभ्यासात् प्राप्यते दृष्टिः कर्म सिद्धि प्रकाशिनी रत्नादिसदसज्ञानं न शास्त्रादेव जायते दृष्टापचारजः कश्चित् कश्चित् पूर्वापराधजः तत्सङ्करात् भवत्यन्नो व्याधिरेवं त्रिधा स्मृतः यथा निदानं दोषोत्थः कर्मजो हेतुभिर्विना महारम्भोऽल्पके हेतावातङ्को दोषकर्मजः विपक्षशीलनात् पूर्वः कर्मजः कर्मसंशयात् गच्छत्युभयजन्मातु दोषकर्मक्षयात् क्षयं द्विधा स्वपरतन्त्रत्वाद् व्याधयोऽन्त्या पुनर्द्विधा पूर्वजा पूर्वरूपाख्या जातः पश्चादुपद्रवाः यथा स्वजन्मोपशयाः यथा स्वजन्मोपशयाः स्वतन्त्राः स्पष्टलक्षणाः विपरीतास्ततोऽन्ये तु विद्यादेवं मलानपि ताल्लक्षयेदवहितो विकुर्वाणान् प्रतिज्वरन् तेषां प्रधानप्रशमे प्रशमोषां यतस्तथा पश्चात् चिकित्सेत्तूर्णं वा बलवन् तेषां प्रधानप्रशमे प्रशमोषां यतस्तथा पश्चाच्चिकित्सेत्तूर्णं वा बलवन्तमुपद्रवं व्याधिक्लिष्टशरीरस्य पीडा करतरो हि सः विकारनाम कुशलो न जिह्रियात् कदाचन न हि सर्वविकाराणां नामतोऽस्ति ध्रुवा स्थितिः स एव कुपितो दोषः समुत्थानविशेषतः स्थानान्तराणि च प्राप्य विकारान् कुरुते बहून् तस्माद्विकारप्रकृतिरधिष्ठानान्तराणि च बुद्ध्वा हेतुविशेषांश्च शीघ्रं कुर्यादुपक्रमम् दूष्यं देशं बलं कालम् अनलं प्रकृतिं वयः सत्त्वं सात्म्यं तथाहारमवस्थाश्च पृथग्विधाः सूक्ष्माः समीक्ष्यैषां दोषौषधनिरूपणे यो वर्तते चिकित्सायां न स स्खलति जातुचित् गुर्वल्पव्याधिसंस्थानं सत्त्वदेहबलाबलात् दृश्यतेऽप्यन्यथाकारं तस्मिन्न वहितो भवेत् गुरुं लघुम् इति व्याधिं कल्पयंस्तु भृशभ्रुवः अल्पदोषाकलनया पथ्ये विप्रतिपद्यते ततोऽल्पम् अल्पवीर्यं वा गुरुव्याधौ प्रयोजितम् उदीरयेत्तरां रोगान् संशोधनमयो गतः शोधनं त्वतियोगेन विपरीतं विपर्यये क्षिणुयान्नमलानेव केवलं वपुरस्यति अतोऽभियुक्तः सततं सर्वमालोच्य सर्वथा तथा युञ्जीत भैषज्यम् आरोग्याय यथा ध्रुवम् वक्ष्यन्ते तः परं दोषा वृद्धिक्षयविभेदतः पृथक् त्रीन् वृद्धिसंसर्गस्त्रिधा तत्र तुतान्नव त्रीनेव समया वृद्ध्या षडेकस्यातिशायने त्रयोदश समस्तेषु षड्व्येकातिशयेन तु एकं तुल्याधिकैश्च तारतम्यविकल्पनात् पञ्चविंशतिमित्येवं वृद्धैः क्षीणैश्च तावतः एकैकवृद्धसमता क्षयैः षट्ते पुनश्च षट् एकक्षयद्वन्द्ववृद्ध्या सविपर्ययापिते भेदाद्विषष्टिनिर्दिष्टः त्रिषष्ठः स्वास्थ्यकारणम् संसर्गात् सुहृदिरादिभिस्तैषां दोषांस्तु क्षयसमता विवृद्धिभेदैः आनन्त्यं तरतमयोगतश्च यातान् जानीयादवहितो मानसो यथा स्वम् इति श्रीवैद्यपदिसिंहगुप्तसूनु श्रीमद्वाग्भटविरचितायाम् अष्टाङ्गहृदयसंहितायां सूत्रस्थाने दोषभेदीयो नाम 12 हरे कृष्ण।